Namaste devotees. In this video, I will chant a mantra to get desired job. You have to keep Mother Goddess Saraswati's photo or Lord Hayagreeva's photo in front of you while chanting this mantra. Chant this mantra for 108 times until you get desired job. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यथा अनामा ओजः आचके। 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 शुचिम् अर्कैः बृहस्पतिम्। अध्वरेषु नमस्यथा अनामा ओजः आचके शुचिम् अर्कैः बृहस्पतिम् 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 अध्वरेषु नमस्यथा अनामा ओजः। आचके। शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यथा अनामा ओजः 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 शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यथा अनामा ओजः आचके। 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 शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यथा। अनामा ओजः आचके। शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यथा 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 अनामा ओजः आचके।